सर्वेभ्यः नमः। आदौ त्रिवारम् ओङ्कारः। ॐ। संस्कृतभारत्याः गीताजयन्ती कार्यक्रमं प्रति सर्वेषां स्वागतम्। मम नाम मरुत्, युवगणस्य कार्यकर्ता। अहं यूसी डेविस् विश्वविद्यालये पठामि। शुक्रवासरे गीताजयन्ती पर्वदिनम् आसीत्। तन्निमित्तकृत्य अयं कार्यक्रमः भवति। ध्येयमन्त्रेण आरम्भं कुर्मः। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्, आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्षणनुकुर्याम विश्वं शान्तिसमन्वितम्। अस्य कार्यक्रमस्य स्वरूपम् एवं भवति। प्रथमं बालशिक्षणविभागस्य कार्यकर्त्री प्रिया भक्तन् महोदया गीतं गायति। तत्परं संघटनविभागस्य कार्यकर्ता विजय अय्यर महोदयः समाजनिधि विषये किञ्चित् कथयति। पश्चात् प्रचारगणस्य कार्यकर्ता रविशंकर महोदयः अतिथिपरिचयं कारयति। तदनन्तरं भाषणं, धन्यवादसमर्पणं च भवति। कार्यक्रमस्य आन्तपर्यन्तं कृपया तिष्ठतु। अधुना संस्कृतगीतं गायति प्रिया भक्तन् महोदया। नमः सर्वेभ्यः। संस्कृतेन पाठनं संस्कृताय जीवनं, संस्कृतेन पाठनं संस्कृताय अर्पणम्। संस्कृतेन पाठनं संस्कृताय जीवनं, संस्कृतेन पाठनं संस्कृताय अर्पणम्। एकैकपदमपि निक्षिपाम तत्पथे, प्रत्यूहकण्टकम् उत्खनाम तत्पथे। एकैकपदमपि निक्षिपाम तत्पथे, प्रत्यूहकण्टकम् उत्खनाम तत्पथे। लक्ष्यमुन्नतं तदा प्राप्नुयाम तत्पथे, लक्ष्यमुन्नतं तदा प्राप्नुयाम तत्पथे। संस्कृतेन पाठनं संस्कृताय जीवनं, संस्कृतेन पाठनं संस्कृताय अर्पणम्। चिन्तितं व्रतमिदं आचराम जीवने, स्वीकृतं व्रतमिदं न त्यजाम जीवने। चिन्तितं व्रतमिदं आचराम जीवने, स्वीकृतं व्रतमिदं न त्यजाम जीवने। परजनैरपि व्रतं कारयाम जीवने, परजनैरपि व्रतं कारयाम जीवने। संस्कृतेन पाठनं संस्कृताय जीवनं, संस्कृतेन पाठनं संस्कृताय अर्पणम्। संस्कृतेन चिन्तनं
मानसोल्लासनं संस्कृतेन लेखनं सर्वकार्यसाधनं संस्कृतेन चिन्तनं मानसोल्लासनं संस्कृतेन लेखनं सर्वकार्यसाधनं संस्कृतेन भाषणं भरतवर्षभूषणं संस्कृतेन भाषणं भरतवर्षभूषणं संस्कृतेन पाठनं संस्कृताय जीवनं संस्कृतेन पाठनं संस्कृताय अर्पणम् संस्कृताय अर्पणम् संस्कृताय अर्पणम्। धन्यवादः प्रिया भगिनी, सम्यक् गीतवती। सर्वेभ्यः नमः। गीता जयन्ती शुभाशयाः च। मम नाम विजयः। इदानीं हवाई राज्ये इरैवन मन्दिरस्य समीपे अस्मि। I would like to take this opportunity to thank everyone who has been supporting Samskrita Bharati all these years. As you know, once a year we reach out to Sanskritam enthusiasts and encourage them to be a part of the Sanskritam movement by making monetary contributions. Gita Jayanti is an apt occasion for us to think about making such a contribution to an organization like Samskrita Bharati that has been a pioneer in propagating Sanskritam in the US and elsewhere. Some of the key concepts that Gita teaches us, like Nishkama Karma, Yajnaha, Satkaryaya Danam, Samarpana Bhavaha, can all be realized by making a small contribution towards Sanskritam, thereby indirectly helping preserve our Dharma and Sanskrit. Every dollar that we collect towards Samajanidhi is used for the cause of Sanskritam. It could be for launching new activities like the Sanskritam camp for college students, or conducting an year-long program like Sambhashana Shibir Abhiyanam in 2024. It could be for continuing existing projects like Bala Sikshanam, or for overhead needs like an office space in California, liability insurance, maintaining a bookstore facility, or developing Padam, our research and training center in Virginia. Making a contribution is easy. You can go online or by other means. All the details are there in sbusa.org. Earlier this month, I did my Samarpanam, and I urge all of you to do the same in the next few days, but before December 31st. Jayatu Samskritam, Jayatu Bhagavad Gita. Aduna Ravishankar Mahodayah अद्यतन कार्यक्रमस्य वक्तुः परिचयं कारयति। उत्तमं, धन्यवादाः। सर्वेभ्यो नमः। अद्यतनस्य गीता जयन्ती विशेष कार्यक्रमे अस्मान् बोधयितुं, गीतायाः महत् सन्देशं श्रावयितुं च अत्र समागतः श्रीमान् स्थानेश्वर आचार्य महोदयः। इदम् अस्माकं परम सौभाग्यम् इति मन्ये। यतोहि अयं महोदयः विमर्शा फाउंडेशन इति एक आधुनिक गुरुकुलस्य संस्थापकाचार्यः, यत्र ऋषि सिद्धानां परंपरागतानां तत्वसिद्धान्तानां अध्ययनं, चिन्तनं, जिज्ञासा निरन्तरं प्रचलति। महोदय तु मूलतः नेपालदेशीयः, अधीतवेदः, अधीतयोगः, न्याय मीमांसा वेदान्तेषु संप्रदायबद्ध शिक्षणं प्राप्तवान्। विशेषतः शैव सिद्धान्ते परिणतः। तंक प्रसाद तिमल्सिना, विद्यानाथ उपाध्याय, रमानंदगिरी, महेशानंदगिरी, रामजी मालवीय, व्रजवल्लभ द्विवेदी, हेमेंद्रनाथ चक्रवर्ती इति बहुभिः गुरुभिः आचार्यैः बहुषु शास्त्रेषु शिक्षणं प्राप्तवान्। दीक्षा गुरु श्रीमान प्रेमचेतन आचार्येण सर्वाधिकार सर्वसाम्राज्य दीक्षाभिः अभिषिक्तः। नेपाली सर्वाम्नाय आदेशेन शैवाचार्यत्वेन अधिकृतः अस्ति। नेपालस्य महेन्द्र संस्कृत महाविद्यालये पुनः
वाराणस्यां सम्पूर्णानन्द संस्कृत महाविश्वविद्यालये च पदवीं प्राप्तवान्। मार्टिन् लूथर् यूनिवर्सिटी जर्मनी अत्र भारतीय तत्त्वशास्त्रे PhD उपाधिं प्राप्तवान्। नेपाल संस्कृत विश्वविद्यालये तन्त्रशास्त्राध्ययन विभागस्य संस्थापकाचार्यः अयं महोदयः। यूनिवर्सिटी ऑफ कैलिफोर्निया सेंटा बार्बरा, वाशिंगटन यूनिवर्सिटी इन सेंट लूइस, सैन डिएगो स्टेट यूनिवर्सिटी एतेषु महाविद्यालयेषु अध्यापन सेवान् कृतवान्। साम्प्रतं स्टोनी ब्रूक यूनिवर्सिटी न्यूयॉर्क अत्र डिपार्टमेंट ऑफ एशियन एंड एशियन अमेरिकन स्टडीज अत्र सेवारतः अस्ति। महोदयं स्वागतं व्याहरामि, कृपया अस्मान् बोधयतु इति सादरं प्रार्थये। नमस्करोमि रविशंकरः। नमस्ते गोविंद महाभागा सर्वेपि संस्कृतप्रेमिणः, सुरभारती सेवा तत्पराः, संस्कृतभारती सम्बद्धाः महानुभावाः। अद्य भगवद्गीता विषयम् अवलम्ब्य किञ्चित् निवेदयामि। तत्र अहम् उक्तवान् अस्मि विभूतियोगं विश्वरूपदर्शनं च अवलम्ब्य किञ्चित् वक्तव्यमिति। सर्वोपनिषदो गावो दुग्धा गोपाल नंदनः पार्थो वत्सः सुधीर भोक्ता दुग्धम गीतामृतम महत् इति उक्तिः सर्वेपि जानन्ति एव। यद् उपनिषदः गौस्वरूपाः, तत्र च दुग्धम गीतामृतम भगवान् श्रीकृष्णः गोपालनन्दनः कश्च भोक्ता पार्थो वत्सः सुधी भोक्ता। यह खलु सुधी, यस्य सुष्ठु धी सुधी अस्ति, यह पंडितः अस्ति, स तत् भोक्तुं शक्नोति इति। पार्थो वत्सः सुधीर भोक्ता दुग्धम किमिति तद् दुग्धम गीतामृतमिति। अतः गीतामृतेऽपि भगवत्ताया स्वरूप विश्लेषण अवकाशे विभूति योगस्य विश्वरूप दर्शन योगस्य च प्राथम्यं भवति। तत्र विभूति योगे किल भगवत्ताया उदयः कथं भवति, तस्य साक्षात् अनुभूतिः कथं कर्तुं शक्यते, कुत्र भगवत्ता अस्ति इति यन्निवेद्यते तस्य एव विस्तारः विश्वरूप दर्शन योगे भगवत्ताया प्रसारः कथं सर्वं व्याप्नोति, कथं च भगवत्ता तदुपरि अपि विद्यते, यतः विश्वमयत्वं भगवत् स्वरूपस्य तथैव विश्वतीर्णत्वम् अपि तत्र विश्वरूप दर्शन योगे वर्ण्यते। प्रथमतः विभूति योगे विचारणीयम् एतदस्ति भवद्भिः, अहं सर्वस्य प्रभवः मत्तः सर्वं प्रवर्तते, अहमात्मा गुडाकेशः सर्वभूताशयस्थितः, अहमादिश्च मध्यं च भूतानाम् अन्त एव च। तत्र वारं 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 वृषं भगवान् श्रीकृष्णः अहमिति शब्दस्य प्रयोगं करोति। तत्र अहंकार इति न आशयः, अत्र अहं शब्दः शुद्ध परब्रह्मवाक्यः। अत्र भगवतः श्रीकृष्णस्य चिन्मात्रघनस्य आनन्दमात्र स्वरूपस्य पूर्ण संविद्मयस्य भगवत्ता रूपस्य ज्ञाने सति अहमिति अनुभूतौ भगवत्ता दृश्यते। यद् अस्मिन् लोके सर्वेपि प्राणिनः प्रतिक्षणम् अहम् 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 इति अहमहमात्मिकां बुद्धिं कुर्वन्ति, तत्र यत् अहमिति वक्ति तत् संविद्रूप एव भगवान् बहिः भासितं वस्तुजातं कीटपर्यन्तं व्याप्नोति ब्रह्मस्वरूपम्।
कश्च अहमिति वक्ता। अहमिति कीटादारभ्य ब्रह्मपर्यन्तं कीटोऽपि अहमिति अनुभवति। कीटः संस्कृतं न ब्रूयात्, अहम् इति शब्दस्य प्रयोगं मा कुर्यात्। तथापि सति तत्र स्वानुभूति तु अस्त्येव। कुक्कुरा अपि स्वात्मानम् अनुभवितुम् अर्हन्ति। सर्वेपि जीवा स्वात्मानम् अनुभवितुं शक्नुवन्ति। यः स्वात्मानुभवः अस्ति, अहं शब्दस्य स एव अर्थः अस्ति। तत्र यदि अहम् इति प्रयुज्यते, तत्र प्रयुज्यमाने अहं शब्दस्य अनुभूति इति यदि अर्थः अस्ति, अनुभूतेः शुद्धस्वरूपस्य भगवत् स्वरूपता अत्र अहमात्मा गुणाकेश अहमादिश्च अन्त्यं च इत्यादि शब्दैः भगवान् बारं निवेदयति। यत् तव हृदि मम हृदि च समेषां हृदि अहम् अहमिति आकारेण प्रतिभासते, तत् सर्वं भगवत् स्वरूपमेव अस्माभिः व्यष्टितया स्वकीये शरीरे मनसि वा अहमिति अनुभूति विधीयते। यः खलु सर्वान् व्याप्य एकेनैव सर्वोऽहम् इति अनुभवितुं शक्नोति, स खलु भगवान् भवति। तादृशश्च भगवान् श्रीकृष्ण एव। तत्र विभूति योगे प्रथमतः उदीयमाने ज्ञाने सति भगवत्ताया उत्कृष्ट रूपेषु दर्शनं कर्तुं शक्यते। पुनश्च विश्वरूप दर्शने सति भगवत्ताया तत्र उत्कर्षस्य संपन्न स्वरूपत्वात् सर्वत्र भगवत्ता एव अनुभूयते इति एव भेदः। प्रथमतः भगवत् स्वरूपता कथम अनुभूतिपथ आनेतव्या इति विभूति योगः। तत्र भगवत्ताया उदयः प्रथमतः अहमी एव भवति, अतएव अहमात्मा गुणाकेश इति भगवान् उक्तवान्। तत्र यद् अहम् अहम् इति भगवान् कथयति, तन्न यद् अहङ्कारमाश्रित्य न यत्सेति मन्यसे। तत्र अर्जुन अपि बद्धोऽपि पशुः स्वात्मानम् अहमिति अनुभवत्येव, परन्तु तादृशीम् अनुभूतिम् अहमात्मिकां त्यक्त्वा भगवद्रूपाम् अनुभूतिम् अहमात्मिकाम् अवलम्ब्य पुनश्च विभूति दर्शनं भवति। अत्र अहम द्वौ भेदौ भवितव्यौ। ये केच जीवाः बद्धा तेषां या अनुभूति अहमात्मिका, यश्च भगवान् परमेश्वरः श्रीकृष्णः तस्य च समष्टि रूपस्य अनुभूति स्वरूपत्वात् सर्वव्यापकत्वात् तादृश अहमात्मका अनुभवः। अतएव अहम शब्दस्य द्विविधो अर्थः अत्र विधातव्यः। तादृशश्चायमहमिति शब्दः कथमिति वेदानां सामवेदोऽस्मि, वसवः रुद्राणां ये केपि रुद्रस्वरूपत्वेपि रुद्राणां शङ्करश्चास्मि। तत्र वासुकी अपि अहमेव अस्मि, तत्र साम अपि अहमेव अस्मि। यत् विभूतिमत् सत्त्वं श्रीमधुर्जितमेव वा तत्तदेवावगच्छत्तं मम तेजोंश संभवम्। अत्र सर्वान्तिमे निष्कर्षे किं भवति, यत्र ऐश्वर्यं भवति, यत्र ऐश्वर्यं विद्यते तत् सर्वमपि ऐश्वर्यं भगवत्ता स्वरूपमेव भवति। भगवतः ऐश्वर्यमेव सर्वत्र विकीर्यते, न तु ऐश्वर्यं पृथक् भगवत्ता पृथक् इति। यत्र यत्र ऐश्वर्यम् अस्ति ईश्वरः तत्र तत्र भवति। तदेव ऐश्वर्यं भवति यत्र उत्कृष्टता उत्कर्षः भवति।
प्रह्लादश्चास्मि दैत्यानां इवन् दैत्येषु अपि तत्र उत्कर्षः भवति चेत् भगवान् एव तत्र प्रकटीभवति। एवं शनैः शनैः अस्माभिः अभ्यस्यमाने सति किं ज्ञायते? भगवत्ताया उदयः द्रष्टुं शक्यते। कथं द्रष्टुं शक्यते? यत्र उत्कर्षः अस्ति, ज्ञानस्य उत्कर्षः भगवद्रूप एव, धनस्य उत्कर्षः भगवत् स्वरूप एव, शक्तेः उत्कर्षः भगवत् स्वरूप एव, अमृतस्य उत्कर्षः भगवत् स्वरूप एव। उत्कर्षः खलु भगवद्रूपः, ऐश्वर्यं भगवत् स्वरूपं। यदि तथा अस्माभिः व्याख्यायते तर्हि भगवत्ताया व्याप्तिः ज्ञायते। अस्य भगवत्ताया व्याप्तिज्ञानस्य पुनश्च प्राचुर्यं कुत्र भवति? अस्य प्राचुर्यं भवति विभूतिदर्शनान्ते, तत्र विश्वरूपदर्शनसमये। तत्र विश्वरूपदर्शनसमये भगवान् किं करोति? पश्य मे रूपमैश्वरम्, मम रूपं त्वं प्रत्यक्षं द्रष्टुम् अर्हसि इति भगवान् उक्तवान्। पुनश्च भगवान् कथयति न हि शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा, स्वचक्षुषा त्वं द्रष्टुं न शक्नोषि, यतः तैजसं यत् चक्षु भवति न तत्र सूर्यो भाति न चन्द्रतारकौ, तवैव भान्ताम् अनुभाति सर्वं, तस्य भाषा सर्वमिदं विभाति इति भगवत्तायाः सर्वावभासकत्वात् सूर्यचन्द्रादि अपि तेनैव तस्यैव ज्योतिषा भासितत्वात् भगवतः अवभासनम् अनेन चक्षुषा न कर्तुं शक्यते। अतः भगवान् एव दिव्यं चक्षु ददाति किल। एतेन भगवत् स्वरूपाय साक्षात्कारस्य उपाय अपि भगवान् एव अस्ति। भगवान् एव स्वात्मानं प्रकटीकरोति। यः साक्षात् कर्तुं शक्नोति तस्य कृते भगवान् दृष्टिं ददाति। तदनन्तरं भगवतः अत्र वर्णनं भवति महायोगेश्वर इति। योगेश्वर पदं महायोगेश्वर पदं च अत्र आवृतमस्ति। अतः अस्माभिः किं ज्ञेयं भवति? श्रीकालिकाक्रमे भगवती महायोगेश्वरी कथ्यते। अत्र च भगवद्गीतायां भगवान् वासुदेवः महायोगेश्वरः कथ्यते। परन्तु तत्र कालिकाक्रमे भगवती न खलु महायोगेश्वरी एव कथ्यते, महाचण्डयोगेश्वरी इति चण्डपदवीमपि अवधारयति। अत्र तु चण्डत्वं नास्ति, अत्र तु महायोगेश्वर इति एव वर्णितमस्ति इति यदि कश्चन चिन्तयति तर्हि तेन पठितव्यं भवति। अत्र भृशम् आवृतमस्ति दंष्ट्राकरालानि भयानकानि। अत्र भयदायकत्वं भगवतः विश्वरूपस्य यदा प्रकटीकरणं भवति तदा भीतिरुदेति। भीतः अर्जुनः कीदृशः भवति? भीतः भवति। पुनश्च प्रहृष्टोऽस्मि भीतोऽस्मि। तत्र अर्जुनः कथयति कथमस्मि अहम् इति। अहं विचार्यमाणे सति प्रहृष्टोऽस्मि, हर्षितोऽस्मि, परन्तु भीतोऽपि अस्मि। कीदृश्यम् अनुभूति? यत्र भगवतः समग्रत्वमपि दृश्यते। यत् चन्द्रमा अपि अस्ति, सूर्यः अस्ति, पृथिवी अस्ति, ये के ऋषयः भवन्ति, सिद्धाः भवन्ति, देवाः भवन्ति, दानवाः भवेयुः, यत् किञ्चिदपि भूतम् अस्ति, भविष्यदस्ति, वर्तमानम् अस्ति, यत् किञ्चिदपि जीवितम् अस्ति, स्थावरम् अस्ति, जङ्गमम् अस्ति, यत् किञ्चिदपि वस्तुजातं भवति तत्सर्वं भगवत् स्वरूपमेव इति विश्वरूपदर्शनस्य तात्पर्यं भवति। अत्र भगवत्ता कुत्र अस्ति इति न चिन्त्यते। भगवता कुत्र अपि अस्ति इति नास्ति इति वक्तुमपि न शक्यते, यतः भगवत्ताया व्यवच्छेदः एव न भवति। भगवान् सर्वव्यापकः अस्ति। अतः
भगवद्विषये कुत्र अस्ति इति प्रश्न एव नोदयति। कुत्र इति तु यद् व्याप्तं यद् व्यष्टिवस्तु भवति तदेव कुत्र अस्ति, अत्र अस्ति, तत्र नास्ति इति प्रयोग अपि भवितुं शक्नोति। भगवान् सर्वत्र सर्वदा सर्वथा व्याप्य तिष्ठति इति अत्र विश्वरूपदर्शनस्य महत् तात्पर्यं भवति। तत्र विश्वरूपदर्शने पुनः पुनः विचार्यमाणे किं ज्ञायते अस्माभिः, यथा भगवत्ताया वस्तुजाते खिल दर्शनम् आवश्यकं भवति, एतदपि भगवत् स्वरूपं तदपि भगवत् स्वरूपम् इति ज्ञानम् आवश्यकं भवति। तथैव भगवत्ताया विश्वतीर्णता भगवान् इतोपि अधिकमस्ति। किं स्वरूपो भगवान् इति वक्तुमपि न शक्यते। यत् यत् स प्रकाशयति प्रकटयति तदेव अस्माभिः द्रष्टुं शक्यते। ऋषयोऽपि अस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः भवन्ति किल, परन्तु भगवान् एव निश्चिनोति कः शक्नुयात् द्रष्टुं तमिति। अतः भगवतः विश्वतीर्णत्वमपि एतेनैव ज्ञायते। अत्र प्रत्येकस्मिन् पदे उपनिषदां श्रुतिपदानाम् अवलम्बनं भवत्येव। अत्र पादस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात् सभूमिः सर्वतः स्पृत्वा तिष्ठत् देक दशाङ्गुलं सोत्यतिष्ठत् दशाङ्गुलं। अस्माभिः अत्र विचारयितुं शक्यते खलु ऋग्वेदे यजुर्वेदे च पुरुषसूक्तमपि यदस्ति त्रिपाद ऊर्ध्व उदयपुरुषः पादस्येहा भवत् पुनः। अत्र श्रुतिः किं कथयति, अयं पुरुषः सहस्रशीर्षा अस्ति, सहस्राक्षः सहस्रपात् अस्ति। विश्वरूपताया अत्र एव वर्णनं भवति। भगवान् पुरुषोत्तमः विश्वरूप अस्ति इति पुरुषसूक्त एव वर्णितमस्ति। त्रिपाद ऊर्ध्व उदयित पुरुषः, अस्य विश्वतीर्णत्वमपि अत्रैव वर्णितमस्ति। यत्किञ्चित् व्यष्टिजातं यत्किञ्चिदपि लोके विकीर्णं जड़ चैतन्य भावेन विस्तीर्णं वस्तुजातमस्ति, तत्सर्वं भगवत्ताया विस्तारभूतम् अस्ति इति एतेन ज्ञातुं पार्यते। अतः अस्माभिः विभूतियोगस्य पुनश्च विश्वरूपदर्शनयोगस्य अध्ययनसमये बारं एतद् विचारणीयं भवति यद् भगवत्ताया साक्षात्कारः कथं करणीयः। अत्र लोके एव अस्माभिः चक्षुषा एव यद् दृश्यते, सरसामस्मि सागरः, यदि भवान् तत्र सागरं द्रष्टुं गच्छति चेत् सागरं दृष्ट्वा चिन्तनीयं भवति अयं सागरः खलु भगवान् एव, भगवत् स्वरूप एव। हिमवान् अपि भगवान् एव। तत्र वृक्षेषु अपि भगवत्ता अस्ति कुत्रचित्। तथा वारं वारम् अभ्यस्य यदा भगवत्ताया साक्षात्कारस्य सामर्थ्यम् उदेति, सामर्थ्य उदयानन्तरं तत्र विश्वरूपदर्शनस्य सामर्थ्यं जायते। अतः क्रमशः एव विभूतियोगः तत्पश्चात् विश्वरूपदर्शनम् अत एव उपदिष्टं भगवतः। तत्र किमस्ति दर्शनस्य औचित्यं किं भवति, यावत्कालपर्यन्तं विभूतिदर्शनं भवति तावत्कालपर्यन्तं सर्वत्र एव निरवच्छिन्न भगवत्ताया साक्षात्कारः अनुभूतिश्च न जायते। यत् भगवत्ताया स्वरूपं विभूतियोगद्वारा दृष्टं ज्ञातं च परिचितम् अस्ति, तदेव भगवत्ताया वास्तवं स्वरूपं सर्वत्र सर्वव्यापकं सर्वेषु पदार्थजातेषु उपस्थितं निरवच्छिन्नम् अस्तीति ज्ञानम् अत्र विश्वरूपदर्शनद्वारा ज्ञायते। एतदेव अहं भवन्तं निवेदयितुम् इच्छामि। नमो नमः।
धन्यवादः स्थानेश्वर महोदय। भगवतः विभूतिरूपाणि तस्य विश्वरूपं च सम्यग्रीत्या विशदीकृतवान् अस्ति। यद्यपि कार्ये व्यस्तः अस्ति तथापि अस्माकं निमन्त्रणं पुरस्कृत्य अस्मिन् कार्यक्रमे उद्बोधनं कृतवान् इति वयं धन्याः स्मः। सर्वेभ्यो नमस्काराः। मम नाम राधिका। न्यूयार्क् संस्कृतकेन्द्रस्य कार्यकर्त्री अस्मि। विरामकालेऽपि एतं गीताकार्यक्रमं द्रष्टुं स्थानेश्वरमहोदयस्य भाषणं श्रोतुं च आगतेभ्यः सर्वेभ्यः श्रोतृभ्यः संस्कृतभारतीपक्षतः धन्यवादान् समर्पयामि। संस्कृतभारत्याः प्रचारगणस्य कार्यकर्तॄणां साहाय्येन अयं कार्यक्रमः आयोजितः। तेभ्यः अपि च अन्येभ्यः सर्वेभ्यः कार्यकर्तृभ्यः च संस्कृतभारतीपक्षतः धन्यवादाः। संस्कृत अनुरागिणां सहयोगेन एव संस्कृतभारत्याः कार्याणि सिद्ध्यन्ति। भवत्सु नैके समाजनिधिं समर्पितवन्तः स्युः। अन्ये अपि संस्कृतकार्याय निधिं समर्पयन्तु इति अस्माकं निवेदनम्। Thanks to all those who have already contributed towards Samajanidhi. We request others also to contribute. Details can be found on our website sbusa.org. Adhuna Mangalashloken Samapayamah. Om Sarve Bhavantu Sukhinah, Sarve Santu Niramayah, Sarve Bhadrani Pashyantu, Ma Kaschid Dukkha Bhag Bhavet. Om Shanti Shanti Shantihi. जयतु संस्कृतं, जयतु भगवद्गीता। पुनर्मिलामः। शुभरात्रिः।